स्तमं रचनं कुरु विश्वं देव सवितर्तुर्तानि परासु वा यद्भद्रं तन्महासु वा यस्य ज्ञानदया सिन्धोरगाधस्यानभावनाः सेव्यतामक्षयो धीराः स श्रीयचामृताय च नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः अस्माभिः गते पाठे यत् पठितं तदेकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य स्वर्गवर्गस्य अस्माकं क्रमे षट्पञ्चाशः पाठः सप्तपञ्चाशश्च श्लोकः प्रवृत्तः। तत्र पञ्चनामानि ज्वालायाः पठितानि। वह्नेर्द्वयोर्ज्वालकीलावर्चिहेति शिखा स्त्रियाम् इति। ततः द्वे नामनि अग्निकणस्य पठितानि। त्रिषु स्फुलिङ्गोऽग्निकणः, स्फुलिङ्गः अग्निकणः इति च। ततः सन्तापस्य द्वे नामनि पठितानि। सन्तापः संज्वरः समौ इति तत्र पठितम्। इदानीं तावत् सप्तपञ्चाशस्य पाठस्य आरम्भः अस्माकं क्रमे भवति। वयम् एकम् अग्रिमं पद्यं पठामः अद्य। तत्र यमस्य 14 नामानि सन्ति, तानि पठ्यन्ते। धर्मराजः पितृपतिः, समचर्ति परेतराट्, समचर्ति इत्येव अस्ति वा अथवा न? समवर्ति दोषः अस्ति, तदेव एकक्षणं सम्यक् करोमि। समवर्ति, धर्मराजः पितृपतिः, समवर्ति परेतराट्, कृतान्तो यमुना भ्राता, शमनो यमराड्यमः। एतानि अस्मिन् पद्ये विद्यमानानि नामानि अद्य पठ्यन्ते। कालो दण्डधरः श्राद्धदेवो वैवस्वतोऽन्तकः इति अग्रे पठिष्यामः। तर्हि आगच्छामः, व्याख्याम् अनुसरामः। तत्र तत्र क्षणमेकम्। हम्म। आ, धर्मराजः इति अस्ति। धर्मस्य राजः तावदेव। राजाः सखिभ्यश्टच् इति सूत्रेण धर्मराजन् इति नकारान्तात् शब्दात् समस्त शब्दात् समासशब्दात् टच् प्रत्ययः विधीयते। टचः अ अवशिष्यते, धर्मराजन् अ। ततः न स्तद्धिते इत्यनेन टिलोपः भवति। राजन् इत्यत्र विद्यमानस्य अन् इत्यस्य लोपः जायते। धर्मराज अ धर्मराज। ततः विभक्तिकार्ये कृते धर्मराजः इति रूपं सिद्धं भवति। धर्मस्य राजा सः भवति। अतः ततः अग्रिममस्ति पितृपतिः, पितॄणां पतिः इत्युच्यते। नाम अस्माकं ये पितरः वर्तन्ते तेषां पतिः, स्वामी सः भवति। यथा योग्यं कर्मफलं तत्र ददाति। अतः पितृपतिः इत्यपि तस्य नाम वर्तते। सम्यक्। ततः अस्ति समवर्ती इति। तस्य विग्रहः उच्यते समं वर्तितुं शीलम् अस्य। समं नाम समानं, तुल्यं। तस्य वर्तनम् अस्ति, व्यवहारः अस्ति। केनापि साकं क्वचित् दाक्षिण्यं, क्वचित् कोपः इति नास्ति। यथा कर्माणि सन्ति तद्वत् व्यवहारः तस्य सकाशात् जीवैः प्राप्यते। अतः सम इति कर्मण्युपपदे वृत् वर्तने इति धातोः
वृतु इत्यस्य वृत् अवशिष्यते। अ, तच्छीलार्थे सुप्यजातो णिनिस्ताच्छील्ये इति सूत्रेण णिनि प्रत्ययः भवति, तस्य इन् अवशिष्यते। सम वृत् इन् धातोः पुगन्तलभूतस्य चैतन्येन गुणः भवति, ऋ स्थाने अर् आगच्छति। समवर्त इन् समवर्तिन् नकारान्तः शब्दः, ततः समवर्ती समवर्तिनौ समवर्तिनः इत्यादीनि रूपाणि भवन्ति विभक्तिकार्ये कृते। ततः परेतराट् इति अस्ति अग्रिमं नाम। परेतेषु, परेतः नाम मृतः अथ परेताः नाम मृताः। मृतेषु राजते। ये मृताः शरीरं त्यक्त्वा त्यक्तवन्तः सन्ति, तादृशेषु मृतेषु सः राजते, ततः तस्य कार्यम् आरभ्यते। हम्म। अतः प्रकृते परेत इति उपपदे तत्र राजृ धातोः, राजृ दीप्त्यर्थकः यः धातुः, तस्मात् धातोः तत्र सत्सु द्विषद्रुः इत्यादि सूत्रद्वारा तत्र क्विप् इति प्रत्ययः भवति। क्विपः सर्वलोपः भवति। ततः तत्र परेत राज इति जाते जकारान्तः एषः शब्दः भवति इत्युक्तं जान्तः। तदनन्तरं परेत राज इति जायते। ततः अस्ति खलु एकं सूत्रं व्रश्च बृहश्च सृज मृज यज भ्राज छशांशः इत्यनेन जकारस्य षकारः भवति मूर्धन्यः। परेत राश, ततः जस्त्वं भवति। षकारस्य डकारः आगच्छति झलाञ्जषोऽन्ते इत्यनेन परेतराड्, पुनः वावसाने इत्यनेन विकल्पेन चर्त्वं कृत्वा परेतराट् परेतराड् इति रूपद्वयं लब्धं भवति। चर्त्वपक्षीयं रूपं मूले दत्तमस्ति परेतराट् इति। ततः हम्म, कृतान्तः इति अग्रिमः शब्दः वर्तते। कृतः अन्तः, अन्तः नाम विनाशः येन। तत्र अस्माकं अ, शरीरात् प्राणान् त्यक्त्वा यमराजः तस्य दूतैः गणैः सह आगच्छति अथवा स्वगणान् प्रेषयति, अतः सः नाशं करोति। अस्तु, अन्ततः एषः यमराजः कः? ईश्वरः एव। पौराणिकी एका कल्पना अस्ति, नाम यमराजः एवमस्ति, क्रूरः अस्ति, दण्डं ददाति, एवं तथा इत्यादिकं। वस्तुतः एषः ईश्वरः एव। तदेव यदा सः उत्पत्तिं करोति तदा सः विष्णुः, यदा पालनं करोति तदा ब्रह्मा, यदा विनाशयति तदा शङ्कररूपः, यमरूपः वा इति वक्तुं शक्यते। अस्तु, तर्हि विनाशम् अपि करोति सः। अतः कृतः अन्तः येन इति बहुव्रीहिः, सः तर्हि कृतान्तः इत्यपि उच्यते। कृतान्तो यमसिद्धान्तदैवाकुशलकर्मसु, अन्येषु अर्थेषु अपि कृतान्तशब्दः अपि भवति। यमार्थे तु अस्ति एव, सिद्धान्तः अपि कृतान्तः भवति। दैवार्थः, अकुशलार्थे अपि कृतान्तशब्दः भवति, पुनः कर्मार्थे अपि कृतान्तशब्दः भवति इति अत्र ज्ञातव्यम्। एषा पङ्क्तिः प्रायः मेदिनीकोशस्य अस्ति वा? एकक्षणं पाठभेदमपि पश्यन् भवामि। स्थूलपुस्तकमेकमस्ति। हम्म, हा, हा, मेदिनीकोशे एवम् अस्ति। अत्र PDF मध्ये मेदिनी उद्धरणं न दत्तम् अस्ति, किन्तु मेदिनीकोशे तत् अस्ति। अस्तु, ततः यमुनायाः भ्राता, यमुना भ्राता इति अस्ति खलु अत्र। यमुना काचित् नदी अपि अस्ति, तत्र भारतदेशे प्रवहति।
तस्याः पात्रत्वमपि अस्ति पुराणेषु अपि च महाभारतादिषु तस्याः एषः भ्राता अस्ति इति। यमुना भ्राता तावदेव। अग्रे अस्ति शमनः इति नाम। शमयति। तर्हि तत्र धातोः तत्र ल्यु इति प्रत्ययः भवति। शम इति णिजन्तः धातुः, तस्मात् ल्यु प्रत्ययः भवति, तस्य अनादेशः भवति शम। तत्र णिच् आन, णेः लोपः भवति, शम आन नाम शमनं करोति इति। सः नाम नन्दिग्रहीपचादिभिः लुणिन्य चैतन्य ल्युप् प्रत्ययः कर्तृर्थे अस्ति। सः शमनं करोति, अतः सः शमनः अपि अस्ति। शमनं कस्य करोति? तद् अस्मिन् शरीरे चेतनायाः शमनं करोति, तां चेतनां स्वीकृत्य अन्यत्र नयति, यथा यथं तत्र कर्मफलं ददाति इति वा भवितुम् अर्हति। ततः अग्रे कथयति, विश्वकोशस्य उदाहरणं ददाति। शमनं शान्तिवधयोः, वधं वधार्थे स्वीकर्तुं शक्यते, अथवा शान्तिमपि यमराजः कर्तुं शक्नोति, चिन्ता नास्ति। अतः तत्र एवम् अर्थद्वयं तत्र विश्वकोशे उक्तमस्ति। अपरम् अपि अस्ति तत्र, शमनः श्राद्धदैवते इति। तत्र श्राद्धार्थे दैवतार्थे चापि श्राद्धश्च दैवतञ्च श्राद्धदेव दैवते इति तत्र अनयोः अर्थयोः अपि शमनशब्दः प्रयुज्यते इति भावः। शमनं क्षन्तव्यम्। अग्रे अस्ति यमराट् इति शब्दः। तर्हि तत्र कथयति, यमेन अर्थात् संयमेन। तत्र यमः इत्यस्य संयमः इत्यपि अर्थः भवति। कथं? भवन्तः महर्षि पतञ्जलिना रचितं योगदर्शनं यदि पश्यन्ति, तत्र अष्टाङ्गयोगे तावत् प्रथमः यः यमः, तस्य यमस्य तत्र निर्वचनं व्यासभाष्ये भगवता बादरायणव्यासेन इत्थमुक्तं वर्तते। यम्यन्ते उपरम्यन्ते नियम्यन्ते स्वस्वविषयेभ्यः इन्द्रियाणि यैः ते यमाः इति योगदर्शनस्य व्यासभाष्ये उक्तं वर्तते। नाम यानि इन्द्रियाणि अस्माकं वर्तन्ते, तानि इन्द्रियाणि तेषाम् इन्द्रियाणां विषयेभ्यः तत्र उपरमतां नीयन्ते, विरमतां नीयन्ते, तादृशाः एते नाम संयमरूपाः यमाः भवन्ति। अहिंसा सत्यास्ते ब्रह्मचर्यापरिग्रहरूपाः। अतः यमः नाम एकप्रकारेण संयमः एव वर्तते। अतः यमः सः यमराट् संयमेन राजते। अतः यम इति कर्मण्युपपदे करणे उपपदे राजधातोः प्रकृते क्विप् प्रत्ययः भवति। तत्र सत्सु द्विषदृः इत्यादि इत्यादि सूत्रद्वारा एव तत्र क्विप् प्रत्ययः भवति, तस्य सर्वलोपः भवति। अतः सम यमराज इति जान्तः शब्दः सिद्धः भवति। ततः षत्वं जष्ट्वं विकल्पेन चर्त्वम् इत्यादिकं कृत्वा यथा पूर्वं पतेत् परेत राट् इति साधितं, तद्वत् यमराट् इति रूपं सिद्धं भवति। पद्ये अन्तिमं नाम उक्तं वर्तते। पद्ये अन्तिमम् अस्ति, इतोपि नामानि तु सन्ति, तानि अग्रिमे पाठे पठिष्यामः। अग्रिमं नाम वर्तते यमः। तस्य कृते शब्दः प्रयुक्तः अस्ति यमयति इति। यमनं तत्र करोति इति। अतः तत्र यम इति धातोः अच् प्रत्ययः भवति। केन? नन्दिग्रहीपचादिभ्यः लुणिन्यचः। यमयति इति णिजन्तात् धातोः अच् भवति। अचः तत्र लुक् भवति। ततः तत्र क्षन्तव्यम्, णेः तत्र णेर्णिट् इति लुक् भवति। यम अ यम विभक्तिकारे कृते यमः इति रूपं सिद्धं भवति। तत्र आम् विश्वकोशस्य
काञ्चित् पङ्क्तिम् उद्धरति। यमो दण्डधरे ध्वांशे, नाम दण्डधरार्थे यमः शब्दः प्रयुज्यते। ध्वांशः, ध्वांशार्थात् काकः संयमार्थे अस्ति। यमजेऽपि, यमजः, यमात् जायते यः कः इति द्रष्टव्यं। यमजेऽपि च इति विश्वः इति विश्वकोशे तत्र उक्तं वर्तते इति भावः। इति अद्यतनस्य पदस्य शब्दानाम् एषः अर्थः अस्ति। कश्चन प्रश्नः अस्ति चेत् अद्यतनपाठम् आदाय वदन्तु महोदय। महोदय नमस्ते। मम महोदय अत्र कर्ण अर्थे या या यमेन राजते महोदय केन सूत्रेण अत्र उत्पदं समासः कृतः? उपपदमति। अस्तु। अस्तु इत्युक्ते महोदय उपपदम् अतिङ् अस्ति चेत् यत्किमपि कारकं योजयित्वा उपपदसमासः कर्तुं शक्नुमः। केषाञ्चन उपपदानां निर्देशः पाणिनिना साक्षादपि कृतः वर्तते। यथा कर्मण्यण, तत्र कर्म नाम कर्मभूतम् उपपदं तत्र अपेक्षितं भवति इति। इदानीं वयमत्र पश्यतु, अ, तत्र यमेन राजते इत्यत्र क्विप् इति प्रत्ययं कुर्वन्तः स्मः। तर्हि तत्र क्विप् इति प्रत्ययः केन सूत्रेण कृतः इति चेत् सत्सु द्विषद्रुहदुहयोजविदुहितच्छिदजिनीराजामुपसर्गेऽपि क्विप् इत्युक्तम्। सम्यक्। तस्य अर्थः कः? नाम एते सत् सु दुषि इत्यादयः ये सन्ति धातवः परिगणितः, एभ्यः क्विप् भवति। उपसर्गभूतम् उपपदम् अस्ति नास्ति चेदपि, परन्तु सुबन्तम् उपपदं तत् भवेत्। तर्हि तत्र कण्डीषन् न कृतमस्ति यत् सुबन्तम् उपपदं कर्म वा भवतु, करणं वा भवतु, सम्प्रदानं वा भवतु इति नोक्तं वर्तते। अतः प्रयोगानुरोधेन, लक्ष्यानुरोधेन तत्र सुबन्तम् उपपदं कीदृशं वा स्वीकरणीयं चिन्ता तत्र नास्ति। क्विप् अनेन भविष्यति सत्सुदुः इत्यनेन, समासः तु उपपदमतिङ् इत्यनेन भविष्यति। अस्तु महोदय एकवारं समवर्ति इति पुनः उच्यतां महोदय। भवान् तदा पाठे आगतः आसीत्? अहं महोदय किञ्चित् किञ्चित् विलम्बेन। हा, न एषः विचारः यदा पाठितः तदा भवान् आसीत् वा पाठे? न महोदय तदा न नास्ति कक्षायां। समं वर्तितुं नाम तुल्यभावेन, समानभावेन वर्तितुं शीलं, स्वभावः अस्ति यस्य। अत्र सम इति कर्मण्युपपदे अथवा सुबन्ते उपपदे, सुपि सुपि उपपदे सुप्यजातु इत्यनेन णिनिः भवति। णिनिः इत्यस्य इन् अवशिष्यते, समवर्त इन्। तदा ऋकारस्य गुणः भवति, समवर्त इन्, समवर्तिन् इति जायते। ततः यथा नकारान्तपुल्लिङ्गशब्दाः भवन्ति स्वामिन् इत्यादयः, तद्वत् अत्रापि रूपं भवति, समवर्ति, समवर्तिनौ, समवर्तिनः इत्यादि। अस्तु परेत् परेत् राट् इति तत्रापि महोदय सत्सु द्विषु इति सूत्रेण आम् कृत् आम् प्रत्ययः आम्। योजित्वा। अस्तु परेत् इत्युक्ते महोदय अत्र मृत्यु अस्ति। मृतः, यः मरणं मृत् प्राप्तवान् अस्ति। अस्तु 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 ए- अस्तु महोदय एकः धन्यवादः। शब्दः प्रेत इत्यपि अस्ति, प्रेतः। हा? तत् तस्यापि अर्थः मृतः इत्येव भवति। परेतः इति उभयथा अपि वर्तते। अस्तु हम्म। अस्तु अस्तु महोदय महोदय अवगतं महोदय। शमनम् इति शान्तिवधयोः तत्र शान्ति तु अवगच्छामि, वधः इति हननम् हा, इति तदपि अर्थे वा? हा स्वीकर्तुं शक्यते, यतः तस्य कार्यमेव तदस्ति खलु, आगत्य नयति। नयति, परन्तु वधः तु वस्तुतः हा, मृतानां नयति, वधः करोति वा? तथापि नाम कदाचित् दुष्टानां दण्डनं
अथवा तेषां विनाशः वधशब्देन विवक्षितः स्यात् इति भाति। यतोहि मां यदि पृच्छति तर्हि पृथक्तया, नाम मम मम विचारानुसारं पृथक्तया तत्र उपरि कश्चन धर्मराजः उपविष्टः अस्ति, सः सर्वमेव व्यवस्थापयति इति किमपि नास्ति। एषः ईश्वरः एव। विष्णुः, ब्रह्मा, महेशः, शिवः, एकस्य एव शक्तेः नामानि सन्ति। केवलं तस्य कार्याणि अवगन्तुं भिन्नभिन्ननामकरणम्, अपि च भिन्नं भिन्नं भिन्नभिन्नरुचिकराः रुचिकरकथाः तत्र पुराणमाध्यमेन बोधिताः सन्ति, जनाः सरलतया अवगच्छेयुः। वस्तुतः सः एकः एव। अतः यदि सः ईश्वरः स्वीक्रियते यदि, यथा मम दृष्टिः अस्ति, तर्हि तु परम उपादानकारणरूपः सः ईश्वरः एव। तदा वयं तं सिद्धान्तमपि स्वीकुर्मः एव, यत् यत् नाम सः एव पालकः, सः एव उत्पादकः, सः एव पालकः, सः एव प्रध्वंसकः च। अतः प्रध्वंससमये सः तत्र नाम हननं करोति इत्यपि वक्तुं शक्यते इति चिन्तयामि। विशेषेण अत्र पुराणप्रसङ्गः कश्चन अस्ति अथवा कापि कथा स्यात् यदि, तत्तु द्रष्टव्यं महोदय। हाँ, मनोज महोदय। आचार्य नमस्कारः। नमो अत्र परेतराट् इत्यत्रापि क्विप् प्रत्ययः, यमराड्यमः इत्यत्रापि क्विप् प्रत्ययः यमराट्, समानः धातुः। केवलं यमराट् इत्यत्र यमः भिन्नः ओ शब्दः। यमराट् इति वा? अस्तु अस्तु, अहं चिन्तितवान् तत्र द्विविधं रूपम् अस्ति इति। आम्, अस्तु महोदय, भेदः मया एषः। दोषः। आम्, अस्तु अस्तु, तर्हि स्पष्टं खलु? अधुना स्पष्टम्। सम्यक् सम्यक्। अन्यः कोऽपि प्रश्नः मान्यः? तर्हि उत्तमम्। अग्रिमे पाठे अग्रिमं पद्यमादाय तत्र पठिष्यामः। कश्चन प्रश्नः इतोपि यदि स्यात् अथवा गतपाठमादाय स्यात् तर्हि समूहे भवन्तः पृच्छन्तु, अहं यथासमयम् अवश्यं वदिष्यामि। मङ्गलं तर्हि कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सर्श्रिये चामृताय च। एवञ्च तत्र अमरकोशः इत्याख्यस्य प्रथमकाण्डस्य स्वर्गवर्गस्य एषः सप्तपञ्चाशः श्लोकः, सप्तपञ्चाशः पाठः, अष्टपञ्चाशश्च श्लोकः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः शुभदिनं।